శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతానః శృण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाचभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः ओम्. भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः, स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांति. नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि. अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात्. सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठते, सर्वं जगदिदं त्वयि लयमेष्यते, सर्वं जगदिदं त्वयि प्रत्येते. त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं. ब्रह्मभूर्भुवः सुपरों गणाधीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रुद्धम्. एतत्तव मनुस्वरूपम्. अकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नाथः सन्तानम् तगंहिता सन्धिः. तैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता. ओं गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलब्धाङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च शिष्ठ्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः. नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः.
ॐ निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः परं शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरथरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ आवदः महद्धारं धातारं सर्वसम्पदः लोकाभिरामं श्रीरामं भूयो भूय नमाम्यहम् आर्तानामार्तिगन्धानां वेदानां वेदिनाथनं वेदां कालदण्डं तं रामचन्द्रं नमाम्यहम् नमः कोदण्डहस्ताय सन्देशधराय च खण्डितारदैत्याय रामाय रावणनिवारणे रामाय रामभद्राय रामचन्द्राय व्यवसे रघुनाथाय नाथाय सीताय पदये नमः अकृतपृष्ठसप्तयोपाक्षदत्सो महाबलौ आगर्णपूर्णधन्वानो रक्षेधां रामलक्ष्मणो तन्नत्तगवधीकट्के सावभारुसरोऽभ्यः गच्छन्नमाकृतो नित्यं सावभारुसलक्ष्मणः अच्युतानन्द गोविन्द नमोद्धारणमेजयात् न सन्देशकलारोहा सत्यं सत्यं वदाम्यहं सत्यं सत्यं पुनः सत्याविदमुच्यते वेदात् शास्त्रं परं नास्ति न वैभं केशुवात्भरं शरीरे धरीभूते व्याधिग्रस्ते जले हरे औषधं जाग्नोऽयं देयो नारायणो हरिः आलोट्य सर्वशास्त्राणि विचार्य पुनः पुनः इदमेहं भूनिष्पन्दं देयो नारायणो हरिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् श्री गणेश जय गणेश जय गुरुदेव साई महेश श्री गणेश जय गणेश जय गुरुदेव साई महेश श्री गणेश जय गणेश जय गुरुदेव साई महेश पार्वती नंदन हे परमेश पार्वती नंदन हे परमेश राम कृष्ण हरि गोविंद विठ्ठला राम कृष्ण हरि गोविंद विठ्ठला ब्रह्मण्यं ब्रह्मन्
जय गुरुदेव साई महेश जय गुरु साई राम जय गुरु साई राम गुरु सत्य साई राम जय गुरु साई राम गुरु सत्य साई राम जय गुरु सत्य साई राम जय गुरु साई राम गुरु सत्य साई राम ब्रह्म साई राम माता पिता गुरु साई राम साई राम
समस्तलोका सुखिनो भवन्तु समस्तलोका समस्तलोका सुखिनो भवन्तु शांति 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 जय बोलो।
बोलो भगवान श्री सत्य साई बाबा जी की।